सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन नृपः आसीत्। एकदा तेन कुतश्चित् कश्चन शुकः सम्प्राप्तः। तस्मै शुकाय पञ्जरं निर्मातुं तेन मन्त्री आज्ञापितः। मन्त्री एकं लोहपञ्जरं कारितवान्। तद् दृष्ट्वा नृपः उक्तवान्, इदानीम् अयं शुकः अस्मिन् पञ्जरे स्थाप्यताम्, किन्तु एतत् पञ्जरम् उत्तमं नास्ति, अन्यत् पञ्जरं कारयितव्यम् इति। दिनद्वयानन्तरं मन्त्री रजतनिर्मितं पञ्जरम् आनीतवान्। तत् पञ्जरं दृष्ट्वा एतद् अपि सुन्दरं नास्ति, इतोपि सुन्दरं पञ्जरं कार्यताम् इति असूचयत् राजा। अस्मिन् अवसरे मन्त्री सुवर्णपञ्जरं निर्माप्य आनीतवान्। अस्य कारणार्थं 5 दिनानि अपेक्षितानि अभवन्, किन्तु तदपि दृष्ट्वा राजा अवदत्, भवान् धनविषये चिन्तनम् अकृत्वा इतोपि रम्यं पञ्जरं कारयतु इति। मन्त्री बहुमूल्यरत्नखचितं पञ्जरं कारयित्वा आनयत्। तस्य निर्माणाय 10 दिनानि अपेक्षितानि अभवन्। नृपाय तत् पञ्जरं बहु अरोचत। नृपः मन्त्री च पञ्जरं स्वीकृत्य तद्भवनं गतवन्तौ, यस्मिन् भवने सः शुकः लोहपञ्जरे स्थापितः आसीत्। तत्र गतवन्तौ तौ नितरां व्यथितौ जातौ, यतोहि सः शुकः पञ्जरे एव मृतः आसीत्। पञ्जरस्य निर्माणाय 15 यानि दिनानि व्यतीतानि। तेषु दिनेषु शुकस्य अन्नजलयोः विषये केनापि अवधानं न दत्तम् इत्यतः पञ्जरस्थः शुकः प्राणवियोगं प्राप्तवान् आसीत्। मनुष्याणामपि स्वभावः एतादृशः एव। जनाः बाह्यशरीरस्य शोभावर्धनाय प्रभूतस्य धनस्य व्ययं कुर्वन्ति, परम् अन्तः स्थितम् आत्मानं कदापि न अवलोकयन्ति। अतः एव जनानां मध्ये मानवता न्यूनीभवति, चेतना म्रियते च, दुःखानि कष्टानि च वर्धन्ते।